एकादश स्कन्धः अथ सप्तमोऽध्यायः। श्रीभगवानुवाच यदा तमा महाभाग तच्चिकीर्षितमेव मे ब्रह्मा भवो लोकपालाः सर्वासं मे अभिकाङ्क्षिणः मया निष्पादितं ह्यत्र देवकार्यमशेषतः यदर्थम् अवतीर्णो अहम् अंशेन ब्रह्मणार्थितः कुलं वैशापनिर्दग्धं नक्ष्यन्ति अन्योन्यविग्रहात् समुद्रसप्तमे ज्ञेतां पुरीं च प्लावयिष्यति यर्ह्येवायं मया त्यक्तो लोकोऽयं नष्टमङ्गलः भविष्यति अचिरात् साधो कलिनापि निराकृतः न वस्तव्यं त्वयैवेगमया त्यक्ते महीतले जनो अधर्मरुचिर्भद्र भविष्यति कलौ युगे त्वं तु सर्वं परित्यज्य स्नेहं स्वजनबन्धुषु मयि आवेश्य मनः सम्यक् समदृग्विचरस्व मगा
यदिदं मनसा वाचा चक्षुर्भ्यां श्रवणादिभिः नश्परं गृह्यमानं च विद्धि माया मनोमयम् पुंसो युक्तस्य नानार्थो भ्रमः सगुणदोषभाक् कर्मा कर्म विकर्णेति गुणदोषधियोभिधा तस्माद्युक्तेन्द्रियग्रामो युक्तचित्त इदं जगत् आत्मनीश्वस्य विततम् आत्मानं मय्यधीश्वरे ज्ञान विज्ञान संयुक्त आत्मभूत शरीरिणाम् आत्मानुभवतुष्टात्मा नान्तरायैर्विहन्यसे दोषबुद्ध्यो भयातीतो निषेधान निवर्तते गुणबुद्ध्या च विहितं न करोति यथार्भकः सर्वभूत सुखित शांतो ज्ञान विज्ञान निश्चयः पश्यन्मदात्मकं विश्वं न विपद्येत वै पुनः श्रीशुक उवाच इत्यादिष्टो भगवता महाभागवतो नृप
उद्धवः प्रणिपत्याः तत्त्वजिज्ञासुरच्युतम् उद्धव उवाच योगेश योगविन्यास योगात्मन् योगसम्भव निःश्रेयसाय मे प्रोक्तः त्यागः सन्न्यासलक्षणः त्यागोऽयं दुष्करो भूमन् कामानां विषयात्मभिः सुतरां त्वयि सर्वात्मन्न भक्तैति मे मतिः सोऽहं ममाहम् इति मूढमतिर्विगाढः त्वन्मायया विरचितात्मनि सानुबन्धे तत्त्वञ्जसा निगदितं भवता यथाहम् संसाधयामि भगवन् अनुशाधिभृत्यम् सत्यस्य ते स्वदृश आत्मन आत्मनोऽन्यम् भक्तारमीश विबुधेष्वपि नानुचक्षे सर्वे विमोहितधियस्तव मायये मये ब्रह्मादयस्तनुभृतो बहिरर्थभावाः तस्माद्भवन्तमनवध्यमनन्तपारम्
सर्वज्ञमीश्वरमकुण्ठ विकुण्ठदिष्ट्यम् निर्विन्नदीरहमुह वृजिनाभितप्तो नारायणं नरसखं शरणं प्रपद्ये श्रीभगवानुवाच प्रायेण मनुजा लोके लोकतत्त्वविचक्षणाः समुद्धरन्ति ह्यात्मानम् आत्मनैवाशुभाषयात् आत्मनो गुरुरात्मैव पुरुषस्य विशेषतः यत्प्रत्यक्षानुमानाभ्यां श्रेयोऽसौ अनुविन्दते पुरुषत्वे च मां धीराः साङ्ख्ययोगविशारदाः आविस्तरां प्रपश्यन्ति सर्वशक्ति उपबृंहितम् एकत्विचित्रचतुष्पादो बहुपादस्तथा पदः बह्वः सन्ति पुरसृष्टाः तासामे पौरुषी प्रिया अत्र मां मार्गयन्त्यर्था युक्ता हेतुभिरीश्वरम् गृह्य
विद्यमानैर्गुणैर्लिङ्गैः अग्राह्यम् अनुमानतः अत्रापि उदाहरन्तीमम् इतिहासं पुरातनम् अवधूतस्य संवादं यदोरमित तेजसः अवधूतं द्विजं कच्चित् चरन्तं कुतो भयम् तवं निरीक्ष्य तरुणं यदुः पप्रच्छ धर्मवित् यदुरुवाच कुतो बुद्धिरियं ब्रह्मण्ण कर्तुस्तु विशारदा यामासाद्य भवाल्लोकान् विद्वांस शरति बालवत् प्रायोधर्मार्थकामेषु विवित्सायां च मानवाः हेतुनैव समीहन्ते आयुषो यशसस्त्रियः त्वं तु कल्पकविर्दक्षः सुभगो मृतभाषणः न कर्ता नेहसे किञ्चित् जडोन्मत्तपिशाचवत् जनेषु दह्यमानेषु कामलोभदवाग्निना न तप्यसे अग्निना मुक्तो गंगाम्बस्त इव पिपः
त्वं हि नः पृच्छतां ब्रह्मण्ण आत्मन्यानन्दकारणम् ब्रूहि स्पर्शविहीनस्य भवतः केवलात्मनः श्रीभगवानुवाच यदुनैवं महाभागो ब्रह्मण्येन सुमेधसा पृष्टः सभाजितः प्राह प्रश्रयावनतं द्विजः श्रीहरये नमः।